सर्वेभ्यः नमो नमः। व्याख्यानस्य चतुर्थे भागे सर्वेषां हार्दिकम् अभिनन्दनं व्याहरामि अहम्। व्याख्यानस्य पूर्वे इदं विचारणीयं यत् विगतव्याख्याने वयं किम् अधीतवन्तः। प्रथमे भागे वयं प्रत्याहारसूत्राणि अधीतवन्तः, द्वितीये भागे संज्ञासूत्राणि अधीतवन्तः, तृतीये भागे अच्सन्धिप्रकरणम् अधीतवन्तः। भागे अस्मिन् अच्सन्धिनिरूपणं वर्तते। अतः अधुना अस्माकं पाठनीयः विषयः हल् सन्धिपरिचयः, इतः परं हल् सन्धिभेदाः, ततः उपसंहारः। अथ व्यञ्जनसन्धि। हल् सन्धि व्यञ्जनसन्धिरित्यपि उच्यते। व्यञ्जनसन्धिपरिचयः सर्वप्रथम विचारणीयम्। व्यञ्जनेषु ज्ञसन्धि भवति, स एव हल् सन्धि इत्युच्यते। क्वचित् व्यञ्जनस्य परे व्यञ्जने सति, क्वचित् च पूर्व हल् किन्तु परे स्वराणां सत्यपि हल् सन्धि भवति। अर्थात् व्यञ्जनस्य स्थाने आदेशः, लोपः, व्यञ्जननिमित्तक आगमश्च व्यञ्जनसन्धि। यो अभूत्वा भवति स आदेशः इति। स्थितस्य वर्णस्य पार्श्वे अपूर्वतया अपरस्य वर्णस्य उत्पत्ति आगमः वर्णस्य अदर्शनं लोपः इति उच्यते। अथ व्यञ्जनसन्धि यथा जगत् धन ईशः। उदाहरणे अस्मिन् पूर्ववर्ती पदस्य अन्ते हल् वर्तते, उत्तरवर्ती पदस्य आदौ इकारः अच् वर्तते। अतः अत्र यो सन्धि भवति स हल् सन्धि इत्युच्यते। किं भविष्यति अत्र जगदीशः। अत्र तकारस्य स्थाने आदेशः भवति दकारः। एवमेव उभाव धन अपि। उदाहरणे अस्मिन् उभाव प्रथमो पदः अस्ति, अतः उभाव अन्ते विद्यमानं वकारस्य स्थाने अत्र लोपः वर्तते, तर्हि उभा अपि इति भविष्यति। एवमेव पचन धन अस्ति। उदाहरणे अस्मिन् प्रथमे पदे अन्तिमवर्णः नकारः वर्तते, यो हल वर्तते। उत्तरपदस्य आदौ अकारः वर्तते, यो अच् वर्तते। तर्हि नकारस्य स्थाने आगमः भवति एकम् एव नवीनं नकारं। तर्हि किं भविष्यति? पचन्नस्ति इति। अथ व्यञ्जनसन्धि आरम्भः। तर्हि व्यञ्जनसन्धेः सर्वप्रथमं सूत्रं स्तो श्चुनाश्चु। सूत्रे अस्मिन् स्तो षष्ठ्यन्तं, श्चुना तृतीयन्तं, श्चु प्रथमान्तम् इति त्रिपदम् इदं सूत्रम्। सकार तवर्गयो शकार च वर्गाभ्यां योगे शकार च वर्गौ स्त इति श्चुत्वसन्धिविधायकं सूत्रमिदम्। अर्थात् सकारस्य शकार वर्णाभ्यां योगे सकारस्य शकारः, तवर्गस्य शकार च वर्गाभ्यां योगे तवर्गस्य क्रमात् च वर्गः आदेशो भवति। उदाहरणेन अधिकं स्पष्टं भविष्यति। तर्हि उदाहरणं रामस् धन शेते। उदाहरणे अस्मिन् रामस् पूर्ववर्ती पदः अस्ति, अतः अस्य अन्ते सकारः वर्तते। उत्तरवर्ती पदस्य आदौ शकारः वर्तते, तर्हि सकारस्य स्थाने पररूप आदेशः भविष्यति स्तोश्चुनाश्चु सूत्रेण। अतः रामश्येति इति निष्पन्नः। एवमेव वृक्षस् धन शेते। उदाहरणे अस्मिन् अपि पूर्ववत् एव वृक्षस् पदे अन्तः विद्यमानं सकारः, दन्त्यसकारः, उत्तरवर्ते शेते शकारः वर्तते आरम्भे। तर्हि उभयोर्स्थाने पररूप आदेशः भविष्यति स्तोश्चुनाश्चु सूत्रेण। अतः वृक्षश्येते इति निष्पन्नम्।
एवमेव सत् धन् चित्। अत्र पूर्ववर्ती पदस्य अन्ते तकारः वर्तते, उत्तरवर्ती इकारः, अतः चकारः अपि। तर्हि तकारस्य स्थाने चकारः आदेशः भविष्यति। स्तोश्चुनाश्चु सूत्रेण किं भविष्यति? सत् चित् इति। एवम् उद् धन् ज्वलम्। अत्र पूर्वम् उद् अस्ति, अन्ते दकारः वर्तते, उत्तरे जकारः वर्तते। तर्हि पररूप भविष्यति केन सूत्रेण? स्तोश्चुनाश्चु सूत्रेण। तर्हि दकारस्य स्थाने अपि जकारः भविष्यति। किम्? उज्ज्वलम् इति। एवमेव अनेकानि उदाहरणानि सन्ति अस्य सन्धेः। सत् चित् रूपम्, अन्यञ्च, तपश्चर्या, रामश्च, तच्च इत्यादयः। इतः परं ष्टुत्वसन्धि। पूर्वसन्धि किं वयं पठितं? च्युत्वसन्धि अथ श्चुत्वसन्धि। तस्य सूत्रं स्तो श्चुनाश्चु। स्तो श्चुनाष्टु। अत्र स्तो षष्ट्यन्तं, श्टुना तृतीयान्तं, श्टु प्रथमान्तं, त्रिपदम् इदं सूत्रं वर्तते। स्तोश्चु श्टुना योगे श्टु स्यात्, अर्थात् सकारस्य शकारटवर्गाभ्यां योगे सकारस्य शकारः, तवर्गस्य शकारटवर्गाभ्यां योगे तवर्गस्य क्रमात् चवर्गः आदेशो भवति। उदाहरणेन अधिकं स्पष्टं भविष्यति। अथ उदाहरणं रामस् धन् षष्ठः। अत्र रामस् पूर्ववर्ती पदः अस्ति, अतः रामस् पदे अन्ते सकारः वर्तते, स तु दन्त्यसकारः अस्ति। तर्हि उत्तरपदे प्रथमो वर्णः शकारः मूर्धन्यशकारः अस्ति। अतः प्रकृतसूत्रेण स्तोष्टुनाष्टु सूत्रेण अत्र दन्त्यसकारस्य स्थाने शकारः एव मूर्धन्यशकारः एव भविष्यति। अतः किं शब्दः भविष्यति? रामषष्ठः। अत्र यो सन्धि भविष्यति स ष्टुत्वसन्धि इत्युच्यते। इतः परम् एवमेव उदाहरणम् अस्ति यत् रामस् धन् टीके। एवमेव टकारः वर्तते उत्तरवर्ती पदस्य आदौ, तर्हि रामष्टीके, टीकते। एवमेव पेश् धन् ता। अत्र उत्तरवर्ती पदे तकारः आदौ वर्तते, अतः पूर्वः शकारः वर्तते, मूर्धन्यशकारः वर्तते, तो ततः किं भविष्यति? पेष्टा। तकारस्य स्थाने टकारः भविष्यति प्रकृतसूत्रेण। एवमेव तत् धन् टीका, तट्टीका। इतः परं चक्रिन् ढौकसः, चक्रन् ढौकसः इति। ढकार ट ठ ढ ट वर्गस्य वर्णः अस्ति, नकार त वर्गस्य वर्णः अस्ति, अतः नकारस्य स्थाने तस्य ट वर्गस्य अन्तिमवर्णः एव भविष्यति। चक्रिन् ढौकस, ट ठ ड ढ ण इति चक्रिन् ढौकस इति निष्पन्नः। इतः परं झषत्वसन्धे, झषत्वसन्ध्यनुसारं झलां झषो अन्ते इति सूत्रम्। सूत्रस्य अर्थः यत् पदान्ते झलां झष् स्यु, अर्थात् यमगणनानां वर्जयित्वा पदान्ते स्थितानां वर्गीयव्यञ्जनानां स्वरे मृदुव्यञ्जने च हसि, अर्थात् परे तद् वर्गीय तृतीयव्यञ्जनम् आदेशो भवति। अवसाने तु तद् वर्गीय प्रथमं तृतीयं वा व्यञ्जनम् आदेशो भवति। शकारस्य अपि डकारो भवति। अवसाने तु टकारो डकारो वा। अयम् आदेशः स्थाने अनन्तरम् अन्तर्तमः इति सूत्रानुसारम् एव भविष्यति। यः यादृशः वर्णः भविष्यति तस्य
तादृश एव आदेशः भविष्यति अत्र इति उदाहरणेन अधिकं स्पष्टं भविष्यति। अतः उदाहरणं वाक् धन् ईशः। उदाहरणे अस्मिन् इदं तु अतीव प्रसिद्ध उदाहरणम् अस्ति। अतः वाक् धन् ईशः इत्यस्मिन् प्रथमे उदाहरणे वाक् प्रथमपदः अस्ति। वाक् प्रथमपदे क इति वर्णः अन्तिम वर्तते। अत्र उत्तरपदे ईकारः इति वर्तते आदौ। अतः ककारस्य स्थाने तस्य वर्गस्य तृतीयो वर्णः आदेशः भविष्यति झलां झषोन्ते सूत्रेण। एवं वागीशः शब्दः निष्पन्नते। ककारस्य स्थाने क ख ग इति तृतीयवर्णः गकारः अस्ति, तर्हि ककारस्य स्थाने अत्र गकारः आदेशः भविष्यति। वागीशः शब्दः निष्पन्नः अत्र। एवमेव अच् धन् अन्तः। अत्र अच् पदे चकारः अन्ते विद्यमानम्। उत्तरवर्ती पदे अकारः पूर्वे विद्यमानमस्ति। अतः चकारस्य स्थाने तस्य वर्गस्य तृतीयो वर्णः च छ ज इति जकारः आदेशः भवति। किं भविष्यति तत् अजन्तः इति शब्दः प्रकृतसूत्रेण भविष्यति। एवमेव जगत् धन् ईशः। उदाहरणे अस्मिन् जगत् प्रथमपदः अर्थात् पूर्ववर्ती पदः अस्ति, तर्हि तस्य अन्ते तकारः वर्तते। उत्तरपदे ईकारः वर्तते आदौ। अतः तकारस्य स्थाने तस्य वर्गस्य तृतीयो वर्णः झलां झषोन्ते सूत्रेण भविष्यति। तत् त थ द इति तृतीयवर्णः दकारः अस्ति। अस्मादेव कारणात् जगदीशः इति शब्दः भविष्यति। तर्हि अस्य शब्दस्य कः संधि वर्तते? जष्टो संधि वर्तते। सुप् धन् अन्तम्। एवमेव एकम् उदाहरणम् अतीव प्रसिद्धम् अतीव प्रचलितं शब्दः अस्ति संस्कृत वाङ्मये सुबन्तम् इति। सुप् प्रथमो पदः वर्तते, पकारः अन्तिम वर्णः अत्र प्रथमे पदे। अन्तः इति उत्तरपदे अकारः वर्तते अत्र। तर्हि पकारस्य तृतीयो वर्णः पवर्गस्य तृतीयो वर्णः किं भविष्यति? बकार। प फ ब इति बकारस्य प्रयोगः अत्र वर्तते पकारस्य स्थाने। तर्हि किं भविष्यति? सुबन्तः इति। एवमेव अन्येपि उदाहरणानि क्रमशः वाक् धन् व्यवहारः। अत्रापि पूर्वमेव वाक् प्रथमो पदः अस्ति, तस्य अन्ते ककारः हलन्त विद्यमानमस्ति, हलन्त्यम् इति। अतः ककारस्य स्थाने तस्य वर्गस्य तृतीयो वर्णः गकारः वर्तते भविष्यति। तर्हि वाक् व्यवहार इति शब्दः निष्पन्नः झलां झषोन्ते सूत्रेण एव। एवमेव वाक् धन् देवता। अत्रापि पूर्ववत् ककारस्य स्थाने गकारः भविष्यति। एवं भूत्वा वाग्देवता शब्दः निष्पन्नो भविष्यति। इतः परम् उत् धन् गमः। अत्र तकारः उत् धन् गमः। पूर्वे पदे तकारः विद्यमानम्, अन्तिम वर्णः अस्ति। तर्हि तकारस्य तृतीयो वर्णः तवर्गस्य तृतीयो वर्णः दकारः त थ द इति दकारः वर्तते। तर्हि दकारः भूत्वा उद्गमः इति शब्दः निष्पन्नः प्रकृतसूत्रेण। अन्तिम उदाहरणम् अहं ददामि। अत्र तत् धन् यथा। अत्र पूर्वपदः तत् अस्ति, तर्हि अन्तिम हल तकारः। अतः तकारस्य तृतीयो वर्णः तवर्गस्य तृतीयो वर्णः को? द। त थ द। अतः तद्यथा तद्यथा इति शब्दः निष्पन्नः प्रकृतसूत्रेण झलां झषोन्ते। इतः परं नवीनं सूत्रं खरि च। खरि सप्तम्यन्तं, च इति अव्यपदम् इति। इत्यत्र द्विपदमिदं सूत्रम्। एवं खरि झलां चरः स्यु, अर्थात् यमगणनान् वर्जयित्वा वर्गीय व्यञ्जनानां खरि परे तद् वर्गीय प्रथम व्यञ्जनं चर इति आदेशो भवति। यथा
उदाहरणेन उद् धन् थानम्। अत्र पूर्वपद उद् अस्ति, तस्य अन्ते दकारः वर्तते। अथ प्रकृतसूत्रेण खरीच सूत्रेण अत्र दकारस्य स्थाने प्रथमो वर्णः भविष्यति तकार इति। दकारः तवर्गस्य तृतीयो वर्णः अस्ति, तर्हि दकारस्य प्रथमो वर्णः तवर्गस्य प्रथमो वर्णः तवर्गः एव भविष्यति। अतः उत्थानम् इति शब्दः निष्पन्नः भविष्यति प्रकृतसूत्रेण। एवमेव उत्तम्भनम् अन्य उदाहरणमस्ति। अत्रापि पूर्ववत् एव दकारः वर्तते, तस्य स्थाने तकारः उत्तम्भनम् इति निष्पन्नम्। एवं अन्येपि उदाहरणानि सन्ति। क्रमशः अहं सर्वे वदामि दिक् धन् पालः। अत्र दिक्पालः गकारः एवमेव तृतीयो वर्णः स्ववर्गस्य, तर्हि गकारस्य स्थाने ककारः प्रथमो वर्णः भविष्यति। कवर्गस्य प्रथमो वर्णः ककारः एव भवति। अतः दिक् स्थाने दिक् उत्तरवर्ती पालः, अतः किं भविष्यति? दिक्पालः। विपत् धन् कालः एवमेव विपत् कालः दकारस्य स्थाने तकारः भूत्वा विपत्कालः इति निष्पन्नः भविष्यति। एवमेव अनुष्टुप् धन् छन्द। अस्मिन् उदाहरणे अनुष्टुप् इति प्रथमो वर्णः प्रथमो पदः, तस्य अन्ते भकारः वर्तते। भकारः स्ववर्गस्य प फ भ तृतीयो वर्णः, अतः भकारस्य स्थाने प्रथमो वर्णः अर्थात् पकारः भविष्यति। एवं भूत्वा अनुष्टुप् छन्द इति भविष्यति। एवमेव अस्मद् धन् पुत्रः। अत्र दकारः विद्यते पूर्वे पदे अन्ते, अतः दकारस्य स्थाने तकारः प्रथमो वर्णः तद्वर्गीयः एव भविष्यति। एवं भूत्वा अस्मत् पुत्रः इति निष्पन्नं खरीच सूत्रेण। उद् धन् पतति एवमेव उत्पतति। विपत् धन् प्रतीकारः विपत् प्रतीकारः। एवं अन्येपि उदाहरणानि सन्ति। एतदनन्तरम् अनुनासिक सन्धि। यरो अनुनासिके अनुनासिको वा। यरो षष्ठ्यन्तम्, अनुनासिके सप्तम्यन्तम्, अनुनासिकाः प्रथमान्तं, वा अव्यपदम् इति अत्र अस्मिन् सूत्रे अनेक पदानि सन्ति। यरः पदान्तस्य अनुनासिके परे अनुनासिको वा स्यात्, अर्थात् अनुनासिक व्यञ्जनेषु परेषु पदान्ते स्थितानां वर्गीय व्यञ्जनानां तद्वर्गीय पंचमो वर्णो अनुनासिकः विकल्पेन आदेशो भवति। तद्यथा वाक् धन् मूल्यम्। अत्र ककारस्य कवर्गस्य अन्तिमवर्णः ङ अस्ति, अत्र किं भविष्यति? वाङ् मूल्यम्। एवमेव विकल्पेन वाग्मूल्यमपि उदाहरणं भविष्यति। वाग्मूल्यं केन सन्धिना उदाहरणं भविष्यति? तर्हि जष्टु सन्धि उदाहरणं भविष्यति। झलां झषो अन्ते सूत्रेण वाक् पदस्य विद्यमानम् अन्तिमवर्णः वाकः, तस्य स्थाने ककारः आदेशः भविष्यति, तर्हि वाग्मूल्यम् इति विकल्पेन एव भविष्यति। अन्यः उदाहरणं षट् धन् मयूखा इत्यस्मिन् उदाहरणे अपि टकारस्य टवर्गस्य अन्तिमवर्णः णकारः भविष्यति, तर्हि ण षण्मयूखाः इति विकल्पेन षण्मयूखाः अपि भविष्यति, षड्मयूखा अपि भविष्यति। एतद् मुरारी इति अन्य उदाहरणे अस्मिन् एतत् तकारः अन्तिमवर्णः मुरारी इति उत्तरपदः, अतः तकारस्य तवर्गस्य अन्तिमवर्णः नकारः अस्ति, तर्हि एतद् मुरारी इति विकल्पेन एतद् मुरारी अपि अस्य उदाहरणं भविष्यति। एकं वार्तिकं प्रत्यये भाषायां नित्यः, अर्थात् अनुनासिकादौ प्रत्यये परे तु नित्यमेव अनुनासिको भवति। यथा चित् धन् मयम्, चित् स्थाने चिन्,
मयट् प्रत्यकारणात् अतः प्रकृतसूत्रेण स्थाने अन्तरतमः सूत्रेण च नित्य अनुनासिक नकारः आदेशः भवति। यथा चिन्धन्मयं चिन्मयम् एवमेव तन्मात्रमपि अन्य उदाहरणम्। अथ पूर्वरूपसन्धि अत्र पूर्वसवर्णसन्धि झयो हो अन्यतरस्यां झय परस्य हस्य वा पूर्वसवर्णः नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्गः चतुर्थः अर्थात् तद्वर्गीय व्यञ्जनात् जशः परस्य हकारस्य तद्वर्गीय व्यञ्जनं विकल्पेन आदेशो भवति। यथा वाक् धन हरि वाघरि अत्र हकारस्य स्थाने ककारस्य वर्गे चतुर्थो वर्णः घ इति भविष्यति, तर्हि वाघहरि शब्दः भविष्यति। विकल्पेन वाघहरि अपि भविष्यति। एवमेव अज् धन हीनम् अत्र पूर्वमेव जकारस्य अर्थात् च वर्गस्य चतुर्थो वर्णः किं झ हकारस्य स्थाने भविष्यति, तर्हि अज्झीनम् इति भविष्यति। विकल्परूपेण अज्हीनम् अपि भविष्यति। अथ अनुस्वारसन्धि मोनुस्वारः इति मान्तस्य पदस्य अनुस्वारो हलि अर्थात् व्यञ्जने परे पदान्ते स्थितस्य मकारस्य अनुस्वारो भवति। यथा हरिं धन वन्दे अत्र हरिं पूर्वपद अस्ति, तर्हि तस्य अन्ते मकारः वर्तते, अर्थात् प फ ब भ म इति मकारः अनुनासिकः अस्ति अत्र, तर्हि तस्य स्थाने अनुस्वारः भविष्यति, यतः उत्तरपदे व्यञ्जनः अस्ति। एतस्मादेव कारणात् हरिं वन्दे इति। एवमेव रामं धन वन्दे रामं वन्दे मकारस्य स्थाने अनुस्वारः भविष्यति। धर्मं चरः एवमेव मकारस्य स्थाने अत्रापि अनुस्वारः भविष्यति। सत्यं च वदः इत्यस्मिन् उदाहरणे अपि सत्यं वद मकारस्य स्थाने अनुस्वारः भविष्यति मोनुस्वारः सूत्रेण। इतः परं पापं धन शान्तम् इत्यस्मिन् उदाहरणे पूर्ववर्ती विद्यमानं पापं पदस्य अन्ते मकारः, अतः तस्य स्थाने मोनुस्वारः सूत्रेण अनुस्वारः भविष्यति। पापं शान्तम् इति शब्दः निष्पन्नम्। एकम् अन्यसूत्रमपि वर्तते नश्चापदान्तस्य झलि, यस्य अर्थः अस्ति यत् नस्य मस्य च अपदान्तस्य झल्यनुस्वारः अर्थात् यमगणनान् वर्जयित्वा वर्गीयव्यञ्जनेषु शशसहेषु च झलिपरेषु अपदान्ते स्थितस्य नकारस्य मकारस्य च अनुस्वारः भविष्यति। यथा यशान्धंसि यशांसि अक्रंधंस्यते अक्रंस्यते इति। इतः परम् अनुस्वारः सन्धे एकम् अन्यत् अपि सूत्रमस्ति अनुस्वारस्य यै परसवर्णः। अनुस्वारस्य यै परे परसवर्णः स्यात् अर्थात् अनुस्वारस्य वर्गीयव्यञ्जनेषु यै परेषु तद्वर्गीय पंचमो वर्ण आदेशो भवति। यवले परे तु य व र ल इत्यादेशो भवति। अथ उदाहरणानि शान् धन त शान्तः अन् धन कित अंकितः मुन् धन चिति मुञ्चिति मुण् धन डनं मुण्डनम् इति। एवमेव अन्यपि सूत्रम् अनुस्वारः सन्धे वा पदान्तस्य वैकल्पिक परसवर्ण विधायकं सूत्रमिदम् अर्थात् पदान्ते स्थितस्य अनुस्वारस्य तु विकल्पेन आदेशो भवति। यथा त्वं धन करोषि विकल्पेन त्वं करोषि अपि। सं धन पृक्तौ संपृक्तौ विकल्पेन संपृक्तौ अपि भविष्यति। इतः परं छत्वसन्धि प्रारंभ षष्ठो अटि झय परस्य शस्य छो वा अटि अर्थात् पदान्ते स्थितात् तद्वर्गीय प्रथम व्यञ्जनात्
परस्य शकारस्य छकारो विकल्पेन आदेशो भवति। छतवमम् इति वाच्यम् इति वार्तिकम्। अर्थात शकारात् परे स्वराः यरलवमनाश्च अम् भवेयु। यथा तद् धन् शिव। उदाहरणे अस्मिन् तत् प्रथमोपद, शिव उत्तरपदः। तत् प्रथमोपदस्य अन्ते तकारः वर्तते, अतः झलां झषोऽन्ते सूत्रेण तस्य तकारस्य स्थाने दकारः भविष्यति, तद् शिव। इतः परं दकारस्य स्थाने स्तोश्चुनाश्चु सूत्रेण जकारः भविष्यति, एवं भूत्वा तत् शिवः। एतदनन्तरं जकारस्य स्थाने चकारः भविष्यति खरिच सूत्रेण तत् शिव इति भविष्यति। एतदनन्तरं इत्यत्र तकारस्य जषत्वेन दकारः भूत्वा तद् धन् शिवः। पुनः दस्य श्चुत्वेन जकारे कृते खरि चेति जकारस्य चकारः। एतदनन्तरं षष्ठोटि सूत्रस्य क्षेत्रः अस्ति। झय प्रत्याहारस्य वर्णः चकारः, अतः तस्य परे शकारः अस्ति। शकारोत्तरवर्ती इकारः अट् प्रत्याहारात् वर्तते अत्र, अतः शकारस्य स्थाने अत्र विकल्पेन छकारः आदेशः भवति। यथा उदाहरणेन तच् धन् शिवः, तत् शिव, तत् शिवापि। तद् धन् श्लोकेन, तत् श्लोकेन विकल्पेन तत् श्लोकेनापि। मृच्छ धन् शकटिकं, मृच्छकटिकं विकल्पेन मृच्छ शकटिकमपि भविष्यति। शिवतुक् अर्थात पदान्तस्य नस्य शेपरे तुग्वा। तात्पर्यमिदमस्ति यत् पदान्तात् नकारात् शकारे परे सति विकल्पेन तुकागमः भवति। अत्र पदस्य हे परे वा नश्च इति सूत्राणाम् अनुवृत्तिर्भवति। यथा सन् धन् शम्भु। उदाहरणे अस्मिन् शकारे परे सति नान्त् पदं तुक् वा भवति। सन् धन् तुक् धन् शम्भु। अत्र तुकस्य आगमः भविष्यति आद्यन्तौ टकितौ इति तुक् कित् अस्ति, यतः अत्र ककारस्य संज्ञा वर्तते। सूत्रे तुक् कित्, अतः उकार ककारयोः इत्संज्ञा भविष्यति। तर्हि यस्य इत्संज्ञा तस्य लोपः भविष्यति। तस्य लोपः सूत्रेण सन् धन्त धन् शम्भु। अस्मिन् स्थितौ, अस्मिन् अवस्थायां स्तोश्चुनाश्चु सूत्रेण तकारस्य चकारः नकारस्य च तस्य वर्गस्य पंचमो वर्णः भूत्वा य सय धन् च धन् शम्भु भवति। षष्ठोटि सूत्रेण अधुना अत्र शकारस्य छकारः सय धन् च धन् शम्भु झरो झरि सवर्णः सूत्रेण चकारस्य लोपः भूत्वा सय धन् छम्भु, अर्थात सय छम्भु विकल्पेन सय छम्भु अपि भविष्यति। छेच्च एवमेव छे सप्तम्यन्तं चकार अव्यपदमत्र द्विपदमिदं सूत्रं ह्रस्वस्य छेतुक्, अर्थात ह्रस्वात् स्वरात् छकारे परे तयोर्मध्ये तुकागमः भवति। तद्यथा शिव धन् छाया। उदाहरणे अस्मिन् शिव धन् तुक् धन् छाया तुकस्य आगमः भविष्यति। तुके ककारः उकारः उभयोरपि वर्णयोः इत्संज्ञा भविष्यति। यस्य इत्संज्ञा भविष्यति तस्य लोपः सूत्रेण लोपः भविष्यति। अतः शिव धन्त धन् छाया इति अवशिष्टम्। इतः परं तकारस्य स्थाने जकारः शिव धन् जकारः धन् छाया। इतः परं खरिच सूत्रेण शिव धन् जकारस्य स्थाने चकारः धन् छाया इति शिवच्छाया शब्दः निष्पन्नः। अस्मिन् सूत्रे ह्रस्वस्य पिति कृति तुक् संहितायां च उभयोः सूत्रयोः अनुवृत्तिर्भवति। पदान्ताद्वा
पदान्तात् पञ्चम्यन्तं वा इति अव्यपदम्। अतः द्विपदमिदं सूत्रं दीर्घात् पदान्तात् छेतुग् वा, अर्थात दीर्घात् पदान्तात् तु विकल्पेन भवति। यथा लक्ष्मी इति दीर्घ इकारः वर्तते अस्मिन् पदे अन्तिमे। अतः लक्ष्मी धन छाया, लक्ष्मी धन तुक् धन छाया, अत्र तुकस्य आगमः पूर्ववत् एव। लक्ष्मी धन त धन छाया, तकारस्य स्थाने जकार, लक्ष्मी धन ज धन छाया। एवमेव खरि च सूत्रेण जकारस्य स्थाने चकार भूत्वा लक्ष्मी धन च धन छाया लक्ष्मीच्छाया इति शब्दः निष्पन्नः। विकल्पेन लक्ष्मीच्छाया अपि भविष्यति। खर अवसानयोर्विसर्जनीयः। खरि अवसाने च पदान्तस्य रेफस्य विसर्गः। यथा सम धन कर्ता, संपरिरम्भ्य कर्तौ भूषणे सूत्रेण सुटस्य आगमः अत्र भविष्यति। सम धन सुट धन कर्ता, सुट टित् अस्ति, अतः टकारस्य उकारस्य अत्र संज्ञा भविष्यति। अवशिष्टं सकार एव केवलं हलन्त्यं भविष्यति। सम धन स धन कर्ता। इतः परं समासुटि सूत्रेण समो रु स्यात्। मकारस्य रकारः भविष्यति सर्धन स्कर्ता इति। इतः परम् अत्रानुनासिकः पूर्वस्य तु वा सूत्रेण रुत्वात् पूर्ववर्णः विकल्पेन अनुनासिकः। यथा स स इति वर्णस्य अन्ते विद्यमानं स्वरः अस्ति, अतः तत् अनुनासिक अकारस्य अनुनासिकः भूत्वा र इतः परमस्ति धन स्कर्ता। एतदनन्तरं खरवसानयोर्विसर्जनीयः सूत्रेण रुत्वस्य सकारः भूत्वा धन स्कर्ता संस्कर्ता सकारद्वयम् इति वर्तते मध्ये, अतः संस्कर्ता इति भविष्यति। इदानीम् अत्र अनुनासिक वर्णे सति अनुनासिकात् परो अनुस्वारः सूत्रेण अनुनासिकस्य अभावः पक्षे पूर्ववर्णस्य अनुस्वारः भवति। यथा स अं स्कर्ता, अत्र अनुस्वारः भविष्यति अनुनासिकस्य स्थाने, अतः संस्कर्ता इति अपि विकल्पेन भविष्यति। अर्थात् समुपसर्गात् सकारादौ कृ धातौ परे मकारस्य सकारादेशो भवति। सकारादेशान्तरं पूर्वस्थितः अकारः अनुनासिकः अनुस्वारयुक्तो वा भवति। सकारादेशान्तरं सकारस्य विकल्पेन लोपः भविष्यति। यथा संस्कर्ता एवं संस्कर्ता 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 इति शब्दानि निष्पन्नानि सन्ति। इतः परं विसर्जनीयस्य सह एकं नवीनं सूत्रमस्ति। खरि अर्थात् विसर्गात् खर् परे सति विसर्गान् सकारः आदेशः स्यात्। अत्र खर् अवसानयोर्विसर्जनीयः सूत्रस्य अनुवृत्तिर्भविष्यति करणीयमेव। यथा चक्रिन् धन त्रायस्व, न छव्य प्रशान् सूत्रेण नकारस्य रुत्वादेशः भविष्यति। एवं भूत्वा अत्रानुनासिकः पूर्वस्य तुग् वा पुनः अनेन सूत्रेण इकारस्य अनुनासिकः इ इति भविष्यति। इ र धन त्रायस्व, पूर्वे चक्रः अस्ति, अतः चक्रेण धन त्रायस्व पक्षे अनुनासिकात् परो अनुस्वारः चक्रेर धन त्रायस्व विकल्पेन खरवसानयोर्विसर्जनीयः सूत्रेण चक्रेण त्रायस्व चक्रिन् त्रायस्व विसर्जनीयस्य सूत्रेण चक्रिंस्त्रायस्व चक्रिंस्त्रायस्व अपि भविष्यति। अन्ते तोर्लि संधि, अतः तस्य किं परिभाषा अस्ति? तोर्लि तवर्गस्य लकारे परे परसवर्ण, अर्थात् तवर्गात् लकारे परे सति
तवर्गान् परः सवर्णः तवर्गस्य परः सवर्णः आदेशः भवति यथा तद् लय। अत्र उदाहरणे अस्मिन् तद् दकारः वर्तते अन्ते, तस्य स्थाने परसवर्ण अर्थात् लकारः एव भविष्यति, तल्लय इति। एवमेव विद्वान् धन् लिखति विद्वान् लिखति इति भविष्यति। इतः परम् इत्थं संक्षिप्तरूपेण वक्तुं शक्यते यत् सन्धिज्ञानं विना वयं न तु शब्दानां विच्छेदं कर्तुं शक्नुमः न च तेषां ज्ञानं कर्तुं शक्नुमः। संस्कृतभाषायाः सम्यक् ज्ञानाय सन्धिज्ञानम् अनिवार्यमस्ति इति अनेन सम्पन्नम् आप्नोति। व्याख्यानस्य भागम् इदम् अन्यत् नवीनं भागम् आदाय पुनरागमिष्यामः। भवेत् तावत् शुभमङ्गलम्।